हरये नमः गुरुवायूरप्पा चरणं नारायणाखिल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा दशकम् 89 वृकासुरवधं विष्णुपरत्वम् रामा जाने जाने यदि ह्यदव भक्तेषु विभवः न सत्यः सम्पत्यः तदिहमदकृत्वा दशमिनां प्रशान्तिं हृद्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवति ये च्युतिगता सत्यः प्रसाद ऋषिदान् विधिशङ्करादीन् केचिद्विभो निजगुणानुगुणं भजन्तः प्रष्टा भवन्ति पदकष्टमदीर्घदृष्ट्या स्पष्टं वृकासुरभूताहरणं किलास्मिन् शगुनिजत्सतु नारतमेकदा धरितदोषमभृच्छदधीश्वरं स च दिदेशगिरीशमुभासितुं न तु भवन्तमभन्तुमसाधुषु तपस्तब्ध्वा घोरं सकलु कुपितः सप्तमदिने शिरक्षित्वा सत्यः पुरहरमुपस्थाप्य पुरतः अधिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वौरे भवति विमुखानां क्वशुपतिः मोक्तारं बन्धमुक्तो हरिणपतिरिव पार्थ प्रात्रवत्सोऽथ मोक्तारं बन्धमुक्तो हरिणपतिरिव प्रात्रवत्सोऽथ दैत्याभीत्यास्मदेवो दिशि दिशि वलते पृष्ठदो तत्तदृष्टिः दुष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तमुद्वीक्ष्य सर्वं दूरादेवाक्रदस्त्वं पडुवडु अबुषा तस्तिषे दानवाय भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करो शङ्कुली मङ्घमौलौ इत्थं दद्वाक्यमूढशिरसि घृतकरः सोऽभदच्छिन्नपादं भ्रंशोह्येवं परोपासितुरपि शकितः शूलिनोऽपि त्वमेव भ्रंशोह्येवं परोपासितुरपि सघतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समातिसन् नदिगस्सत्वतां वेदितुम् अयं पुनरनादरादुदितधृतरोषे भितो अयं पुनरनादरात् उदितधृतरोषे भिधौ हरेऽपि च जिहिंसिषौ गिरिजया धृते त्वामगात् शुद्धं रमाघभुवि पङ्कजलोचनं त्वां विभ्रे विनिघ्नधिपदेन मुदोतितस्त्वं सर्वं क्षमस्य मुनिभर्य भवे सदा मे त्वत्पादचिह्नमिह भूषणमिद्य वादीः निश्चित्य दे च सुदृढं द्वयिभक्तभावाः सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेवमच्युत पुनः श्रुतिदोषहीनं सद्वोच्चयैकधनुमेव वयं भजामः जगद्दृष्ट्यादौ त्वां निगमनिभगैर्वन्दिभिरिव
स्तुतुं विष्णो सच्चेत् परमरसनिर्द्वैतवभुषं परात्मानं भूमन् पशुभवनिदाभाग्यनिवहं परिदावशान्त्यै पवनपुरवासिन् परिभजे. हरये नमः. गुरुवायूरप्पा चरणं नारायणाखिलगुरो भगवन्नमस्ते. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा.